लिंगाय नमः दिव्याय नमः दिव्यलिंगाय नमः भवाय नमः भवलिंगाय नमः सर्वाय नमः सर्वलिंगाय नमः शिवाय नमः शिवलिंगाय नमः ज्वलाय नमः ज्वललिंगाय नमः आत्माय नमः आत्मलिंगाय नमः परमाय नमः परमलिंगाय नमः एतत् सोमस्य सूर्यस्य सर्वलिंगस्थापयति पाणिमन्तं पवित्रं मम दक्षिणांगरुद्राय नमः शतो शांत जगन्नाथांगोगानुग्रहकारणं शिवमेव परमते शिखाराय नमः ओम शिव पश्चिमांगरुद्राय नमः वाहनं कुशभोजश्च वासुकण्ठभूषणं वामे सिद्धिधर्मन्दे वकाराय नमः ओम वाम उत्तरांगरुद्राय नमः यत्र गौत्रदेव सर्वव्यापरमेश्वरं इर्लिंगम्बुजेन त्रिमयकाराय नमः यं ओट्रांगरुद्राय नमः न्यासपूर्वकं व्याख्यास्यामः याते रत्नशिवातनोरघोरापाप्रकाशिनी प्रजानस्तर्वासन्तमयागेशन्ताभिजागशीः सचार्ये नमः अस्मिन्मार्चन्नवे अन्तरिक्षे भवाति नीलग्रीवासनिगन्धाः सर्वाक्षमात्राः सरसे नमः यत्र गौतमदेवं सर्वव्यापरमेश्वरं मूर्ध्वे नमः नासिकायै नमः नीलग्रीवासनिगन्धाः सर्वाक्षमात्राः नीलग्रीवासनिगन्धाः प्रभुर्दामसन्ताकण्ठाः नमः नीलग्रीवासनिगन्धा द्रवगोर्दामसन्ताः उपकण्ठाः नमः नमस्ते स्वान्धाजानान्ताविष्णवे पाभ्यां नमः याते हेतर्मे विष्णुहस्ते उभोवते नमः तयास्मान् विस्मदस्तु यस्मै आवरुभ्य नमस्ते स्वान्धाजानान्ताविष्णवे उपाभ्यां नमः नमस्ते स्वान्धाजानान्ताविष्णवे अस्ताभ्यां नमः सत्योजातप्रपद्यां सत्योजाताय नमो नमः भवे भवेनादि भवे भवस्मः भवोद्भवाय नमः अंगुष्ठाभ्यां नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमः अत्राय नमः कालाय नमः कलविकरणाय नमः बलविकरणाय नमः बलाय नमः बलप्रमथाय नमः सर्वभूतनाय नमः मनोन्मनाय नमः तज्जरीभ्यां नमः अघोरेभ्यो घोरेभ्यो घोरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्तेऽस्तु तरूपेभ्यः मध्यमाभ्यां नमः तत्पुरुषायुभ्ये महादेवाय धीमहि तन्नो प्रचोदयात् अनामिकाभ्यां नमः ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिः ब्रह्माणोऽधिपतिः ब्रह्मा शिवो मे अस्तु सदाशिवो कनिष्ठिकाभ्यां नमः नमो वक्रकेभ्यो देवानागोदयेभ्यः हृदयाय नमः नमो गणेभ्यो गणपतिभ्यो नमः पृष्ठाय नमः नमस्तक्षभ्योदयाभ्यो नमः कक्षाभ्यां नमः हिरण्यवाहवेशेनान्येषां नमः पार्श्वाभ्यां नमः विद्यंफनकवर्तनावसर्योपानवागमुदाम् अनेशन्नस्तेशवाभरस्तनशक्ति जठराय नमः हिरण्यगर्भस्वमुत्पदाङ्गे भूतस्य जातपदेकासीत् सदा धारपृवीञ्जामदेवाङ्गस्मै देववशाधेम नाभ्ये नमः मेनुष्टमसवनमशोनसमना भव परमे वृक्षाय वृद्धाय उत्तमसनादिमप्रदागे कत्ये नमः ये भूतानामतपदयावसिकासिपुत्रः येन्ने विद्यन् भाव्यब्दोदराणो ये पथामतरेक्षयमुदाविदः आनन्दाभ्यां नमः सशिराजातवेदाः अक्षरपरमं वेदानागमश्रोतं गुरुभ्यां नमः ये सत्यवृत्तभाङ्गिकाभ्यां नमः गानुभ्यां नमः ये पथामतरेक्षयमुदागुल्भाभ्यां नमः ये पथामतरेक्षयमुदापादाभ्यां नमः अभ्यवोयुक्तावमोदेव्यं गुरुभ्यां नमः ये सत्यहृदयाय नमः नमो रुद्रेभ्यो ये प्रज्ञान्येभ्याय नमः नीलग्रीवासनिगन्धाः सर्वात्मा मूर्धे नमः अस्य श्रियं सकार्यते स्तोत्रमः नमस्कार आत्मऋषि परमात्मा देवता अव्यक्ता गायत्री सन्तः हंसन्यासध्यानेव योगः हंसाङ्गुष्ठाभ्यां नमः हंसेन्द्रजनेभ्यां नमः हंसोमध्यमाभ्यां नमः हंसीमनाङ्गाभ्यां नमः हंसोकनिष्ठिकाभ्यां नमः हंसाकालतारकपृष्ठाभ्यां नमः हंसां हृदयाय नमः हंसेन सरसे स्वाहा हंसों शिखाय वषुडो हंसेन कवचाय हंसों नेत्रत्रयाय वषुडो हंसास्त्राय वषुडो भूर्भुवस्वरामदिग्बन्धः ध्यानो चप्पु हंसः गायत्री ध्यानं प्रचेदयतु प्रतिपूरुषं यत्वतु त्वतु गतैः सर्व पापैः प्रमुच्यते सर्व भूतेषु अपराधितो भवति ततः
భూత ప్రేత పిశాచ బద్ధ బ్రహ్మరాక్షస యక్ష యమదూత శాకిని ధాకిని సర్ప స్వాపద తస్కరాది జ్వరాది ఉపద్రవాది ఉపఘాతాః సర్వే జ్వలంతం పశ్యంతు మాం రక్షन्तు మమ కుటుంబానాం రక్షन्तు సహకుటుంబానాం రక్షन्तు శివసంకల్పమస్తు శివసంకల్పమస్తు ఓం జయం భూతం భూతం భవిష్యత్ప్రగేణ సర్వం ఏన యజ్ఞస్నాయ సత్వమకాదేవన శివస్వాహ ఉత్తరణానాయం శిఖాయేషులో ఆసుస్పదాన ప్రతిరతం కవదాయో ప్రతిపూర్ష ప్రతిదోష భ్రాంతి నేత్రత్రయాయోషుడు పవజ్ఞే సుతృప్తియ నిత్యస్రాయ పఠు పురస శిరస దృష్ట్యా మనస వచస తథా పద్భ్యాం కరాభ్యాం కర్ణాభ్యాం ప్రణామః సాష్టాంగం నమస్కారం సమర్పయామి. బయలుదేరి గణపతి